शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे एकादशोऽध्यायः। मैत्रेय उवाच चरमः सद्विशेषाणाम् अनेकः असंयुतः सदा परमाणुः स विज्ञेयः नृणाम् ऐक्यभ्रमः यतः सत एव पदार्थस्य स्वरूप अवस्थितस्य यत् कैवल्यं परममहान् अविशेषः निरन्तरः। एवं कालः अपि अनुमितः सौक्ष्म्ये स्थौल्ये च सत्तम संस्थानभुक्त्या भगवान् अव्यक्तः व्यक्तभुग् विभुः। स कालः परमाणुः वै यो भुङ्क्ते परमाणुतां सतः अविशेषभुक् यः तु स कालः परमो महान्। अणुर्द्वौ परमाणुः स्यात् त्रसरेणुः त्रयः स्मृतः जाल अर्क रश्मि अवगतः खम् एव अनुपतन् अगात्। त्रसरेणु त्रिकं भुङ्क्ते यः कालः स त्रुटिः स्मृतः शतभागः तु वेधः स्यात्। तैः त्रिभिः तु लवः स्मृतः निमेषः त्रिलवः ज्ञेय आम्नातः ते त्रयः क्षणः क्षणान् पञ्चविदुः काष्ठां लघूता दश पञ्च च लघूनि वै समाम्नात दश पञ्च च नाडिका ते द्वे मुहूर्तः प्रहरः षड्यामः सप्त वा नृणां द्वादश अर्धपल उन्मानं चतुर्भिः चतुरङ्गुलैः स्वर्णमाशैः कृतः छिद्रं यावत् प्रस्थजलप्लुतं यामाः चत्वारः चत्वारो मर्त्यानाम् अहनी उभे पक्षः पञ्चदशाहानि शुक्लः कृष्णः च मानद तयोः समुच्चयो मासः पितॄणां तद् अहर्निशं द्वौ तावृतुः षडयनं दक्षिणं च उत्तरं दिवि अयने चाहनी प्राहुः वत्सरः द्वादश स्मृतः संवत्सरशतं नृणां
परमायुः निरूपितम्। ग्रह ऋक्ष तारा चक्रस्थः परमाणु आदिना जगत् संवत्सर अवसानेन पर्येति अनिमिषः विभुः। संवत्सरः परिवत्सर इडावत्सर एव च अनुवत्सरः वत्सरः च विदुर एवं प्रभाष्यते। यः सृज्य शक्तिम् उरुधा उच्छ्वसयन् स्वशक्त्या पुंसः अभ्रमाय दिवि धावति भूतभेदः। काल आख्यया गुणमयं क्रतुभिः वितन्वन् तस्मै बलिं हरत वत्सरपञ्चकाय। विदुर उवाच पितृदेव मनुष्याणाम् आयुः परमिदं स्मृतं परयेषां गतिम् आचक्ष्व ये स्युः कल्पाद् बहिः विदः। भगवान् वेदकालस्य गतिं भगवतो ननु विश्वं विचक्षते धीरा योगराद्धेन चक्षुषा। मैत्रेय उवाच कृतं त्रेता द्वापरं च कलिः च इति चतुर्युगं दिव्यैः 12 वर्षैः सावधानं निरूपितं। 4 3 2 च एकं कृतादिषु यथाक्रमं संख्यातानि सहस्राणि द्विगुणानि शतानि च। संध्यांशयोः अन्तरेण यः कालः शतसंख्ययोः तमेव आहुः युगं तज्ञा यत्र धर्मः विधीयते। धर्मः चतुष्पात् मनुजान् कृते समनुवर्तते स एव अन्येषु अधर्मेण व्येति पादेन वर्धता। त्रिलोक्या युगसाहस्रं बहिः अब्रह्मणो दिनं तावती एव निशा तात यन्निमीलति विश्वसृक्। निशा अवसान आरब्धः लोककल्पः अनुवर्तते यावद्दिनं भगवतः मनून् भुञ्जन् 14 स्वं स्वं कालं मनुः भुङ्क्ते साधिकां हि 170 मन्वन्तरेषु मनवः तद्वंशया ऋषयः सुराः भवन्ति च एव युगपत् सुरेशः च अनु ये च तान् एष दैनन्दिनः सर्गः ब्राह्मः त्रैलोक्यवर्तनः। तिर्यङ्क् नृपितृ देवानां सम्भवः यत्र कर्मभिः मन्वन्तरेषु भगवान् बिभ्रत् सत्वं स्वमूर्तिभिः। मनु आदिभिः इदं विश्वम् अवति उदितपौरुषः तमोमात्राम् उपादाय प्रति संरुद्ध विक्रमः। कालेन अनुगत अशेष आस्ते तूष्णीं दिन अत्यये तमेव अनु अपि धीयन्ते लोका भूरादयः त्रयः। निशायाम् अनुवृत्तायां निर्मुक्त शशि भास्करं त्रिलोक्यां दह्यमानायां शक्त्या संकर्षण अग्निना यान्ति ऊष्मणा महर्लोकात् जनं भृगु आदयः अर्दिताः तावत् त्रिभुवनं सद्यः
कल्पान्त येधित सिन्धवः प्लावयन्ति उत्कट आटोप चण्ड वात ईरित ऊर्मयः अन्तः स तस्मिन् सलिल आस्ते अनन्त आसनो हरिः योगनिद्रा अनिमीलाक्षः स्तूयमानः जनालयैः एवं विधैः अहोरात्रैः कालगति उपलक्षितैः अपेक्षितम् इव अस्य अपि परमायुः वयः शतं यद् अधर्मायुषः तस्य परार्धम् अभिधीयते पूर्वः परार्धः अपक्रान्तः हि अपरोद्य प्रवर्तते पूर्वस्य आदौ परार्धस्य ब्राह्मो नाम महानभूत् कल्पः यत्र अभवत् ब्रह्म शब्दब्रह्म इति यं विदुः तस्य एव च अन्ते कल्पः अभूत् यं पाद्मम् अभिचक्षते यद् हरेः नाभिसरस आसीन् लोकसरोरुहम् अयं तु कथितः कल्पः द्वितीयस्य अपि भारत वाराह इति विख्यातः यत्र आसीत् सूकरः हरिः कालः अयं द्विपरार्ध आख्यः निमेष उपचर्यते अव्याकृतस्य अनन्तस्य अनादेः जगदात्मनः कालः अयं परमाणु आदिः द्विपरार्ध अन्त ईश्वरः न एव ईशितुं प्रभुः भूम्न ईश्वरः धाममानिनां विकारैः सहितः युक्तैः विशेषादिभिः आवृतः आण्डकोशः बहिः अयं 50 कोटिविस्तृतः 10 उत्तराधिकैः यत्र प्रविष्टः परमाणुवत् लक्ष्यते अन्तर्गतः च अन्ये कोटिशः हि अण्डराशयः तद् आहुः अक्षरं ब्रह्म सर्वकारणकारणं विष्णोः धाम परं साक्षात् पुरुषस्य महात्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 11 श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द अथ श्रीमद्भागवते तृतीयस्कन्धे 11 मैत्रेय उवाच चरमः सद्विशेषाणामनेको संयुतः सदा परमाणुः स विज्ञेयो नृणामैक्यभ्रमो यतः सत एव पदार्थस्य स्वरूपावस्थितस्य यत् कैवल्यं परममहान् अविशेषो निरन्तरः एवं कालोऽप्यनुमितः सौक्ष्म्ये स्थौल्ये च सत्तम संस्थानभुक्त्या भगवान् अव्यक्तो व्यक्तभुग्विभुः स कालः परमाणुर्वै यो भुङ्क्ते परमाणुतां सतो विशेषभुग्यस्तु स कालः परमो महान् अणुर्द्वौ परमाणू स्यात् त्रसरेणुस्त्रयस्मृतः जालार्करश्म्यवगतः खमेवानुपतन्नगात्
त्रसरेणुत्रिकं भुङ्क्ते यः कालः स त्रुटिस्मृतः शतभागस्तु वेधः स्यात् तैस्त्रिभिस्तु लवस्मृतः निमेषस्त्रिलवो ज्ञेय आम्नातस्ते त्रयः क्षणः क्षणान् पञ्चविदुःकाष्ठां लघूता 15 च लघूनि वै समाम्नात 15 च नाडिका ते द्वे मुहूर्तः प्रहरः षड्यामः सप्तवानृणां 12 चतुर्भिश्चतुरङ्गुलैः स्वर्णमाशैकृतश्छिद्रं यावत्प्रस्थजलप्लुतं यामाश्चत्वारश्चत्वारो मर्त्यानामहनी उभे पक्षः 15 शुक्लकृष्णश्च मानद तयोः समुच्चयो मासः पितॄणां तदहर्निशं द्वौ तावृतुः षडयनं दक्षिणं चोत्तरं दिवि अयने चाहनी प्राहुर्वत्सरो 12 स्मृतः संवत्सरशतं नृणां परमायुर्निरूपितं ग्रहर्क्षताराचक्रस्थः परमाण्वादिना जगत् संवत्सरावसानेन पर्येत्यनिमिषो विभुः संवत्सरः परिवत्सर इडावत्सर एव च अनुवत्सरो वत्सरश्च विदुरैवं प्रभाष्यते यस्सृज्य शक्तिमुरुधोच्छ्वसयन् स्वशक्त्या पुंसो भ्रमाय दिवि धावति भूतभेदः कालाख्यया गुणमयं क्रतुभिर्वितन्वन् तस्मै बलिं हरत वत्सरपञ्चकाय विदुरौवाच पितृदेवमनुष्याणामायुः परमिदं स्मृतं परेषां गतिमाचक्ष्व ये स्युः कल्पात् बहिर्विदः भगवान् वेदकालस्य गतिं भगवतो ननु विश्वं विचक्षते धीर योगराद्धेन चक्षुषा मैत्रेयोवाच कृतं त्रेता द्वापरं च कलिश्चेति चतुर्युगं दिव्यैर्द्वादशभिर्वर्षैः सावधानं निरूपितं 4 3 2 चैकं कृतादिषु यथाक्रमं सङ्ख्यातानि सहस्राणि द्विगुणानि शतानि च सन्ध्यांशयोरन्तरेण यः कालः शतसङ्ख्ययोः तमेवाहुर्युगं तज्ज्ञा यत्र धर्मो विधीयते धर्मश्चतुष्पान्मनुजान् कृते समनुवर्तते स एवान्येष्वधर्मेण व्येतिपादेन वर्धता त्रिलोक्यायुगसाहस्रं बहिराब्रह्मणो दिनं तावत्येव निशातात यन्निमीलति विश्वसृक् निशावसान आरब्धो लोककल्पोऽनुवर्तते यावद्दिनं भगवतो मनून् भुञ्जन्श्चतुर्दश स्वं स्वं कालं मनुर्भुङ्क्ते साधिकां ह्येकसप्ततिं मन्वन्तरेषु मनवस्तद्वंश्या ऋषयः सुराः भवन्ति चैव युगपत् सुरेशश्चानुये च तान् एष दैनन्दिनः सर्गो ब्राह्मस्त्रैलोक्यवर्तनः तिर्यङ्घ्रिपितृदेवानां सम्भवो यत्र कर्मभिः मन्वन्तरेषु भगवान् बिभ्रत्सत्वं स्वमूर्तिभिः मन्वादिभिरिदं विश्वम् अवत्युदितपौरुषः तमो मात्रामुपादाय प्रतिसंवृद्धविक्रमः कालेनानुगताशेष
आस्ते तूष्णीं दिनात्यये तमेवान्वभिधीयन्ते लोका भूरादयस्त्रयः निशायामनुवृत्तायां निर्मुक्तः शशिभास्करं त्रिलोक्यां दह्यमानायां शक्त्या सङ्कर्षणाग्निना यान्त्यूष्मणा महर्लोकाज्जनं भृग्वादयोर्दिताः तावत् त्रिभुवनं सद्यः कल्पान्तैधितसिन्धवः प्लावयन्त्युत्कटाटोपचण्डवातेरितोर्मयः अन्तः स तस्मिन् सलिल आस्तेऽनन्तासनो हरिः योगनिद्रानिमीलाक्षः स्तूयमानो जनालयैः एवं विधैरहोरात्रैः कालगत्योपलक्षितैः अपक्षितमिवास्यापि परमायुर्वयशतं यदर्धमायुष्यस्तस्य परार्धमभिधीयते पूर्वः परार्धोपक्रान्तो ह्यपरोऽद्य प्रवर्तते पूर्वस्यादौ परार्धस्य ब्राह्मो नाम महानभूत् कल्पो यत्राभवद्ब्रह्मा शब्दब्रह्मेति यं विदुः तस्यैव चान्ते कल्पोऽभूत् यं पाद्ममभिचक्षते यद्धरेर्नाभिसरस आसील्लोकसरोरुहम् अयं तु कथितः कल्पो द्वितीयस्यापि भारत वाराह इति विख्यातो यत्रासीत् सूकरो हरिः कालोऽयं द्विपरार्धाख्यो निमेष उपचर्यते अव्याकृतस्यानन्तस्य अनादेर्जगदात्मनः कालोऽयं परमाण्वादिर्द्विपरार्धान्त ईश्वरः नैवेशितुं प्रभुर्भूम्न ईश्वरो धाममानिनां विकारैः सहितो युक्तैः अविशेषादिभिरावृतः आण्डकोशो बहिरयं 50,000,000,000विस्तृतः दशोत्तराधिकैर्यत्र प्रविष्टः परमाणुवत् लक्ष्यतेऽन्तर्गताश्चान्ये कोटिशो ह्यण्डराशयः तदाहुरक्षरं ब्रह्म सर्वकारणकारणं विष्णोर्धाम परं साक्षात् पुरुषस्य महात्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 11 श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।